ष्टोत्तरशतनामावलिः <Sess> ॐ बुधा जनवः ॐ बुधार्चिता जनवः ॐ सौम्या जनवः ॐ सौम्यचित्ता जनवः ॐ शुभप्रदा जनवः ॐ दृढव्रता ॐ दृढपला जनवः ॐ श्रुतिजालप्रबोधकजनमः ॐ सत्यवासाय नमः ॐ सत्यवचसे नमः ॐ श्रेयसाम्पतये नमः ॐ अव्ययाय नमः ॐ सोमजाय नमः ॐ नमः ॐ श्रीमते नमः ॐ सोमवंशप्रदीपकाय नमः ॐ वेदविदे नमः ॐ वेदतत्त्वज्ञायनमः ॐ वेदान्तज्ञानभास्वराजनमः ॐ विद्याविचक्षणा जनम ॐ विदुषे नमः ॐ विद्वत्प्रीतिकरा जनमः वों ऋजवे नमः ॐ विश्वानुकूलसंचारिणे नमः ॐ विशेषविनयान्विता जनमः ॐ विविधागमसारज्ञा जनमः ॐ वीर्यवते नमः ॐ विगतज्वरा जनमः ॐ त्रिवर्कफलदा जनमः ॐ अनन्ता जनमः ॐ त्रिदशाधिपपूजिता जनमः ॐ बुद्धिमते नमः ॐ बहुशास्त्रज्ञा जनमः ॐ बलिने नमः बन्धविमोचकाय नमः बन्धविमोचकाजनवं वक्रादिवक्रगमनाजनमः नमः वासवा जनवः नमः वसुधाधिपाजनवं प्रसादवदना नमः ॐ वन्द्या नमः ॐ वरेण्या जनवः वां नमः ॐ सत्यवते नमः वं सत्यसङ्कल्पा नमः वं सत्यबन्धभे नमः सदादराय नमः सदादरा जनवः नमः सर्वरोगप्रशमनजनमं सर्वमृत्युनिवारका नमः ॐ वाणिज्यनिपुणाजनमं नमः वो वाताङ्गिने नमः ओम वातरोगृते नम स्थूला जनभ स्थैर्युणाध्यक्ष स्थूल अप्रकाशा जनम ओम अकाशनमशात्मे नम ओम घना गगनभूषणा जनम ओम विधिस्तु जनम वम विशालता जनमहं वम विद्वत जनमनोहर जनमहं वम चारुशीला जनमहं वम स्वप्रकाश जनमहं वम चपला जनमहं वम जितेंद्रिय जनमहं वम मुदंग मुख जनमहं वम मखा सक्ता मगधाधिपतये नमः ओ हर नम ओं सौम्य वत्सर संजाताज नम सोम प्रियक ओं सुखिने नम ओं सिंहाधिून ओं सर्वज्ञ नम शिखिवर्ण जम शिवक ओं पीतांबराजनम ं पीतवपुषे नमः ॐ पीतच्छत्रध्वजाञ्चिता नमः ॐ खड्गचर्मधराय नमः ॐ कार्यकर्त्रे नमः ॐ कलुषहारकाजनमः ॐ आत्रेयगोत्रजा जनमः ॐ नमः जनमः विश्वपावनाय नमः

ॐ बाणमण्डलसंश्रिता जनमः ॐ अर्केशाननिवासस्था जनमः ॐ तर्कशास्त्रविशारदा जनमः ॐ प्रशान्ता जनमः ॐ प्रीतिसंयुक्ता जनम ॐ प्रियकृते नमः ॐ प्रियभाषणाज नमः ॐ मेधाविने नमः वम माधवासक्ताय सक्ता जनमा हैं वम मिथुना धीपता जैनमा हैं सुधीये नमा हैं कन्या राशि प्रिया जनमा हैं वम काम प्रदा जनमा हैं वम घनपाला श्रेष्ठ जनमा श्री बुद्धा श्तोतर शदनामा ष्टोत्तरशतनामस्तोत्रम् बुधो बुधार्चितः सौम्यः सौम्यचित्तशुभप्रदः दृढव्रतो श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसाम्पतिरव्ययः सोमजः सुखद श्रीमान् सोमवंशप्रदीपकः वेदविद्वेद तत्त्वज्ञः वेदान्तज्ञानभास्वरः विद्या विचक्षणविभुः विद्वत्प्रीतिकरो ऋजुः विश्वानुकूलसञ्चारी विशेषविनयान्वितः विविधागमसारज्ञः वीर्यवान् विगतज्वरः त्रिवर्गफलदोनन्तः त्रिदशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञः बलिबन्धविमोचकः वक्रातिवक्रगमनो वासवो वसुधादिपः प्रसादवदनो वन्द्यः वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यः वाताङ्गी वातरोगहृत् स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्मादिकारणः अप्रकाशः प्रकाशात्मा घनो गगनभूषणः विधिस्तुत्यो विशालाक्षः विद्वज्जनमनोहरः चारुशीलस्वप्रकाशः चपलश्च जितेन्द्रियः उदङ्मुखो मखासक्तः मगदाधिपतिर्हरिः सौम्यवत्सरसञ्जातः सोमप्रियकरसुखी सिंहाधिरूढ सर्वज्ञः शिकिवर्णः शिवङ्करः पीताम्बरः पीतवपुः पीतच्छत्रध्वजातः खड्गचर्मधरो कार्यकर्ता कलुषहारकः का त्रेजगोत्रजोत्यन्तविनयो चाम पुष्प चाम्पेजपुष्पसङ्काशः चारणो चारुभूषणः वीतरागो वीतभयः विशुद्धकनकप्रभः बन्धुप्रियोजो बन्धुमुक्तः बाणमण्डलसंश्रितः अर्केशाननिवासस्थः तर्कशास्त्रविशारदः शान्तः प्रीतिसंयुक्तः प्रियकृत्प्रियभाषणः मेधावी माधवासक्तः मिथुनाधिपतिः सुधीः कन्याराशिप्रियो कामप्रदो घनफलाश्रयः बुधस्यैवं प्रकारेण नाम्नामष्टोत्तरं शतम् सम्पूज्य विधिवत्कर्ता सर्वान् कामान् अवाप्नुयात् श्रीबुधाष्टोत्तरशतनामावलिः ॐ बुधा जनभः ॐ बुधार्चिता जनवः ॐ सौम्या जनवः ॐ सौम्यचित्ताजनमः ॐ शुभप्रदा जनमः ॐ दृढव्रता जनमः ॐ दृढपलाजनवः ॐ श्रुतिजालप्रबोधगाजनमः ॐ सत्यवासाय जनमः ॐ सत्यवचसे नमः ॐ श्रेयसाम्पतये नमः ॐ अव्यया जनमः Om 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 soma Om ं सोमजा जनमः ॐ सुखदा जनमः ॐ श्रीमते नमः ॐ नमः ॐ वेदविदे नमः ॐ वेदतत्त्वज्ञा जनमः ॐ वेदान्तज्ञानभास्वरा जनम ॐ नमः ॐ विदुषे नमः ॐ विद्वत्प्रीतिकरा जनमः वो ऋजवे नमः ॐ विश्वानुकूलसंचारिणे नमः ॐ विशेषविनयान्विता जनमः ॐ विविधागमसारज्ञा जनवः ॐ वीर्यवते नमः ॐ विगतज्वरा जनवः ॐ त्रिवर्गफलदा जनवः ता जनम त्रदशाधिप त्रिदशाधिपूजिता जनम ओम बुद्धिमते नम वो बघुशास्त्रा जनम बलिने नम वो बंधविमोचका जनम वो वक्रादिवक्रगमना जनम वो वास्वा जनम वो वसुधाधिपन ॐ प्रसादवदना जनवः ॐ वन्द्या जनवः ॐ नमः जनवः वां नमः ॐ सत्यवते नमः वं सत्यसङ्कल्पा नमः ॐ सत्यबन्धभे नमः सदादराय नमः सदादरा सर्वरोगप्रशमनाय नमः वम सर्वमृत्य निबारकाय नमः वम वानिज्य निपुनाय नमः वम बस्यय नमः वम वातां किने नमः वम वात रोगहृते नमः वम स्थूला नमः वम स्थैर्य गुणाध्यक्षाय नमः वम स्थूल सूक्ष्म आदि कारणाय ओम अकाश जनम ओम नमः ओम घना जनम ओम गगनभूषण ओम विधिस्तु जनम ओम विशाला जनम ओम विवज्जन मनोहरा जनम ओं चारुशीला जनम ओं स्वप्रकाशा प्रकाशन वम चपलाय नमः वम जितेंद्रियाय नमः वम बुद्धमुखाय नमः वम मखासक्ताय नमः वम मगधाधिपतये नमः वम हरये नमः वम सौम्यवत्सर संजाताय नमः वम सोमप्रियकराय नमः वम सुखेने नमः ॐ सिंहाधिरूढाजनमः ॐ सर्वज्ञं शिखिवर्णाजनमः ॐ शिवङ्कराजनमः ॐ पीताम्बराजनमः ॐ पीतवपुषे नमः ॐ पीतच्छत्रध्वजाञ्चिता जनमः ॐ खड्गचर्मधरा जनमः ॐ कार्यकर्त्रे नमः ॐ नमः ॐ आत्रेयगोत्रजा जनमः ॐ अत्यन्तविनयाजनमः ॐ नमः ॐ चाम्पेयपुष्पसंकाशाजनमः ॐ चारणाजनः ॐ नमः ॐ वीतरागा जनमः ॐ वीतभजा जनमः ॐ विशुद्धकनकप्रभाजनमः ॐ बन्धुप्रिया जनमः ॐ बन्धुमुक्ता जनमः ॐ बाणमण्डलसंश्रिता जनमः ॐ अर्केशाननिवासस्था जनम ॐ तर्कशास्त्रविशारदा जनम प्रशाता जो प्रीतिसंयुक्ता प्रीति प्रियते नम ओम प्रिय भाषण ओम मेधावि नम ओम माधवासक्ता जो मिथुनाधिपत नम नमः ये कन्या राशि प्रिया नम ं कामप्रदा जनमः घनफलाश्रया जनमः श्रीबुधाष्टोत्तरशतनामावलिस्सम्पूर्णम् बुधाष्टोत्तरशतनामस्तोत्रम् बुधो बुधार्चितः सौम्यः सौम्यचित्तशुभप्रदः दृढं व्रतो दृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसाम्पतिरव्ययः सोमवंशप्रदीपकः वेदविद्वेदतत्त्वज्ञः वेदान्तज्ञानभास्वरः विद्या विचक्षणविभुः विद्वत्प्रीतिकरो ऋजुः विश्वानुकूलसञ्चारी विशेषविनयान्वितः विविधागमसारज्ञः वीर्यवान् विगतज्वरः त्रिवर्गफलदोनन्तः त्रिदशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञः बलिबन्धविमोचकः वक्त्रातिवक्रगमनो वासवो वसुधादिपः प्रसादवदनो वन्द्यः वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यः वाताङ्गी वातरोगहृत् स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्माधिकारणः अप्रकाशः प्रकाशात्मा घनो गगनभूषणः विधिस्तुत्यो विशालाक्षः विद्वज्जनमनोहरः चारुशीलस्वप्रकाशः चपलश्च जितेन्द्रियः मुदन्मुखो मखासक्तः मगदाधिपतिर्हरिः सौम्यवत्सरसञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढ सर्वज्ञः शिकिवर्णः पीतवपुः पीतच्छत्रध्वजातः खड्गचर्मधरो कार्यकर्ता कलुषहारकः का आत्रेजगोत्र विश्वपावणः चाम्पेयपुष्पसङ्काशः चारुभूषणः वीतरागो वीतभयः विशुद्धकनकप्रभः बन्धुप्रियो बन्धुमुक्तः बाणमण्डलसंश्रितः अर्केशाननिवासस्थः तर्कशास्त्रविशारदः प्रशान्तः प्रीतिसंयुक्तः प्रियकृत्प्रियभाषणः मेधावी माधवासक्तः मिथुनाधिपतिः सुधीः कन्याराशिप्रियो कामप्रदो घनफलाश्रयः बुधस्यैवं प्रकारेण नाम्नामष्टोत्तरं शतम् सम्पूज्य विधिवत्कर्ता सर्वान् कामान् अवाप्नुयात् ष्टोत्तरशतनामावलिः ॐ बुधा जनवः ॐ बुधार्चिता जनवः ॐ सौम्या जनवः ॐ सौम्यचित्ता जनवः ॐ शुभप्रदा जनवः ॐ दृढव्रता जनवः ॐ दृढपाला जनवः ॐ श्रुतिजालप्रबोधकजनमः ॐ सत्यवासाय नमः ॐ सत्यवचसे नमः ॐ श्रेयसाम्पतये नमः ॐ अव्ययाय नमः ॐ सोमजाय नमः ॐ सुखदाय नमः ॐ श्रीमते नमः ॐ सोमवंशप्रदीपकाय नमः ॐ वेदविधे नमः Sea, Respect, ं वेदतत्त्वज्ञा जनमः ॐ वेदान्तज्ञानभास्वराजनमः ॐ विद्याविचक्षणा नमः ॐ विदुषे नमः ॐ विद्वत्प्रीतिकरा नमः वों ऋजवे नमः ॐ विश्वानुकूलसंचारिणे नमः ॐ विशेषविनयान्विता नमः ॐ विविधागमसारज्ञा जनवः ॐ वीर्यवते नमः ॐ विगतज्वरा जनवः ॐ त्रिवर्कफलदा जनवः ॐ अनन्ता जनमः ॐ त्रिदशाधिपपूजिता जनमः ॐ बुद्धिमते नमः ॐ बहुशास्त्रज्ञा जनवः ॐ बलिने नमः ॐ बन्धविमोचका जनवः ॐ नमः ॐ वासवाय नमः ॐ वसुधाधिपाय नमः ॐ प्रसादवदनाय नमः ॐ वन्द्या नमः ॐ वरेण्या जनवः वां वाग्विलक्षणजनमों सत्यवते नमः ं नमः जनमं सत्यबन्धवे नमः सदादराय वं सदादरा जनमः वं सर्वरोगप्रशमनजनमं सर्वमृत्युनिवारका जनमः ॐ वाणिज्यनिपुणाजनमः वं नमः वो वाताङ्गिने नमः ोगहृते नम स्थूला जनभ स्थैर्युणाध्यक्ष स्थूल अप्रकाशा जनम ओम अकाशनमशात्मे नम ओम घना जनवगनभूषण जनम ओम विधिस्तु जनम वम विशाल अच्छा जनमहं वम विद्वत जनमनोहर जनमहं वम चारुशीला जनमहं वम स्वप्रकाश जनमहं वम चपला जनमहं वम जितेन्द्रिय जनमहं वम मुदंग मुख जनमहं वम मखा सक्ता जनमहं वम ओ हर नम ओं सौम्य वत्सर संजाताजन ओ सोम प्रियक ओम सुखिने नम ओं सिंहाधिून ओं सर्वज्ञ नम शिवंकराय जम शिवक जनम पीतांबराजनम ॐ पीतवपुषे नमः ॐ पीतच्छत्रध्वजाञ्चिता नमः ॐ खड्गचर्मधराय नमः ॐ कार्यकर्त्रे नमः ॐ नमः ॐ आत्रेयगोत्रजाय नमः ॐ अत्यन्तविनया नमः वं विश्वपावनाय नमः ॐ चाम्बेयपुष्पसङ्काशाजनमः नमः ॐ चारुभूषणजनमः ॐ वीतरागाजनमः ॐ वीतभया जनमः ॐ नमः ॐ बन्धुप्रिया नमः ॐ बन्धुमुक्ता नमः ॐ बाणमण्डलसंश्रिता जनमः ॐ अर्केशान्निवासस्था जनमः ॐ तर्कशास्त्रविशारदा जनमः ॐ प्रशान्ता जनमः ॐ प्रीतिसंयुक्ता जनमः ॐ प्रियकृते नमः ॐ प्रियभाषणाज नमः ॐ मेधाविने नमः वम माधवासक्ताय नमः जनमा हैं नमः मिथुना धीपता नमः हैं वम सुधि ये नमा हैं वम कन्या राशि प्रिया जनमा हैं वम कामा प्रदा जनमा श्री बुधाष्टोत्तर तोतरा संपूर्णम् ष्टोत्तरशतनामस्तोत्रम् बुधो बुधार्चितः सौम्यः सौम्यचित्तशुभप्रदः दृढव्रतो हृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसाम्पतिरव्ययः सोमजः सुखदश्रीमान् सोमवंशप्रदीपकः वेदविद्वेदतत्त्वज्ञः वेदान्तज्ञानभास्वरः विद्या विचक्षणविभुः विद्वत्प्रीतिकरो ऋजुः विश्वानुकूलसञ्चारी विशेषविनयान्वितः विविधागमसारज्ञः वीर्यवान् विगतज्वरः त्रिवर्गफलदोनन्तः त्रिदशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञः बलिबन्धविमोचकः वक्त्रातिवक्रगमनो वासवो वसुधादिपः प्रसादवदनो वन्द्यः वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यः वाताङ्गी वातरोगहृत् स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्मादिकारणः अप्रकाशः प्रकाशात्मा घनो गगनभूषणः विधिस्तुत्यो विशालाक्षः विद्वज्जनमनोहरः चारुशीलस्वप्रकाशः चपलश्च जितेन्द्रियः मुदन्मुखो मखासक्तः मगदाधिपतिर्हरिः सौम्यवत्सर सञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढ सर्वज्ञः शिकिवर्णः पीतवपुः कलुषहारकः मात्रेजगोत्रजोत्यन्तविनयो विश्वपावणः चाम्पेयपुष्पसङ्काशः चारणो चारुभूषणः वीतरागो वीतभयः विशुद्धकनकप्रभः बन्धुप्रियो बन्धुमुक्तः बाणमण्डलसंश्रितः अर्केशाननिवासस्थः तर्कशास्त्रविशारदः शान्तः प्रीतिसंयुक्तः प्रियकृत्प्रियभाषणः मेधवि माधवासक्तः मिथुनाधिपतिः सुधीः कन्याराशिप्रियो कामप्रदो घनफलाश्रयः बुधस्यैवं प्रकारेण नाम्नामष्टोत्तरं शतम् सम्पूज्य विधिवत्कर्ता सर्वान् कामान् अवाप्नुयात्